पुनन्तु मनमोधिय पुनन्तु विश्व आजवः जातवेद पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गम्रणो यत्ते पवित्रमर्चसि अग्ने विदतमन्तर ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्त्वी भक्वीस्तनुवो वेदपृष्टाः तया मदन्तः सदमाद्येषु वयग्स्याम पतयोरजीना वैश्वानरो रश्मिभिर्मा पुनातो द्वातप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीता पृथिवीभिः वर्षिष्ठैर्दैवमन्विः अग्नैदक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्कजः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पौमानिरध्येति ऋषभिः सम्व्रतगं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मदूदकं पवमानी स्वस्तयनीः सुदुगाहि घृतश्च्युतः ऋषिभिः संवृतो रथः ब्राह्मणेष्वमृतं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पवमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो भजं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातो सोमस्वस्त्या वरुणः समीचा यमो राजा प्रणवामि पुनातु मां जातवेदा मूर्जयन्त्या पुनातो भूर्भुवत्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये ए स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। नो गार्षं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखागरते प्रण आयोगं शितारिषते आपोहिष्टामयो भुवस्तानवूर्जे दधातन महेरणाय चक्षसे यो वः शिवतमूरुसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः द्रुपदादिव मुञ्चतो द्रुपदादिवेन्मुमुचानः स्निन्नस्नाद्यैदमलादिव पूतं पवित्रेणैवाज्यम् आपशुन्धन्तु मैनसः भूर्भुवत्सुवो भूर्भुवत्सुवो भूर्भुवत्सुवः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकृभ्यो नमो नमः। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमोषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। पराशक्त्यै च विद्महे जगज्जनन्यै च धीमहि तन्नः शक्तिः प्रचोदयात्। पराशक्ति की श्री वाराही राजमातंगी भुवनेश्वरी महामेरु श्री चक्र स्वरूपिणी अंतर्मुख मीनाक्षी बहिर्मुखामाक्षी प्रत्यक्ष पराशक्तिम्बिका नमः। वसंत नवरात्रि महोत्सवांग सप्तम्याम उपरि अष्टम्याम विशेष अभिषेकाराधन मुहूर्तस्सु मुहूर्तो अस्तु। शुभलग्न शुभवोर शुभनेरामस्तु।